AM. वाल्मीकिरचित आदित्यहृदयम् ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतस्य समागम्य द्रष्टुमभ्यागतोरणम् उपगम्य ब्रवीद् रामं अगस्त्यो भगवान् ऋषि राम राम महाबाहो शृणुकुख्यं सनातनं येन सर्वानरीन् तत्समरे विजयिष्यति आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं यावहं जपे नित्यं निश्चयं परमं शुभं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्धनमुत्तमं लक्ष्मीमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्य व्यवस्थन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको एष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति कवस्विः एष ब्रह्मस्य विष्णुस्य शिवस्कन्दप्रजापतिः महीन्द्रो धनसः कालो यमस्योमो यपाम्पति पितरो वसवसाध्या अश्विनो मरुतो मनुः वायुर्वग्निप्रया प्राणा ऋतुकर्ता प्रभाकरः आदित्य सविता सूर्यकपूषा कपस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः हरिजस्य सहस्राक्षी सप्तसप्तमरीचिमान् तिमिरोन्मदनश्चम्बुस्त्वष्टा मार्तण्ड अंशुमान् हिरण्यगर्भशिशिरस्तमनो भास्करो रविः अग्निगर्भोदिते पुत्र शङ्खशिशिरनाशनः व्योमनादस्तमोभेदी ऋग्वजुसामारकम् धनवृष्टिरवामित्वविन्दिवीदिप्लवङ्गमः आदपी मण्डली मृत्युः पिङ्गलः सर्वधावनः कविरिशो महातेज रक्तः सर्वभवद्वहः नक्षत्रग्रहधाराणमदिपो विश्वभावनम् तेजसामपि तेजस्वी द्वादशत्वं नमस्तु ते इमः पूर्वाय गरे पश्चिमायत्रे नमः ज्योतिर्गणानां पदे दिनाधिपते नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नाम सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशनाचतेजाय सूर्याय आदित्यभक्तते भास्वते सरभक्षाय रौद्राय बुषे नमः समज्ञाय हिमज्ञाय शत्रुघ्नाय मितात्मने कृतज्ञज्ञाय देवाय ज्योतिषां पते नमः सप्तजामीकरावाय वक्त्रिये विश्वकर्मणे नमस्तोभिनिघ्नाय रुचे लोकसाक्षिणे नाशत्येषैभूतं तदेव सजति प्रभुः आयत्येष तपत्येष भक्षत्येष कपस्वी एष दृप्तेषु जागर्तिभूतेषु परिधिष्ठितम् एष चैवाग्नोत्तञ्चं फलं चैवाग्नोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष विप्रभुः येन मापत्कृत्येषु दान्तारेषु भैष्यम् कीर्त्यन् पुरुषः कश्चिन्नावसेतरागमः पूजयस्त्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगणितं जप्ता युद्धेषु विजीष्यति अस्मिञ्चणे महाबाहो रावणं तं वदिष्यति एमुक्त्वा तदागत्यो जगामते यदागतम् एतच्युत्ता महातेजा नष्टशोको भवत्तदा धारयामासु प्रीतो राघवप्रयतात्मवान् आदित्यं प्रेज्ञप्त्वा च परम् अष्टमाप्तवान् विराजम्यशीर्भूत्वा धनुरादिवीर्यवान् रावणं प्रेक्षिष्टात्मा युद्धाय सौभागमत् सर्वयत्नेन महता वदे तस्य भवति अदरविरविधिं निरीक्ष्यरामं वैतमना परमं प्रकृष्यमाण निश्चर्दिंशं विदित्वा सुरगणमद्वितो वचस्वरेति।